वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरण सिद्धांत लघु मंजूषायां शब्दबोध सहकारिकारणेषु योग्यतायाः तृतीयं अंशं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति साध्य बाधः न हेत्वाभासः, द्वितीयः अंशः बाधनिश्चयस्य अप्रामाण्यग्रहकारणत्वे आक्षेपः, तृतीयः अंशः व्यञ्जनाजन्यज्ञाने न बाधज्ञानेन अप्रामाण्यज्ञानम्, ततः बाधनिश्चयस्य सर्वथा प्रतिबन्धकत्वाभावः, ततः अप्रामाण्यग्रहाभावसम्पादनद्वारा योग्यताज्ञानस्य उपयोगः इति प्रतिपादनम्, अन्तिमः अंशः परेतुमतं शक्तिरूपा योग्यता। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः। पक्षे साध्याभावनिश्चयः बाधः, तस्य हेत्वाभासत्वं पूर्वस्मिन् पाठे उपपादितं वर्तते। वस्तुतः साध्यबाधः न हेत्वसाधारणदोषः इति प्रतिपाद्यते। बाधज्ञानस्य पूर्वज्ञान अप्रामाण्यग्राहकत्वे विशेषः प्रदर्श्यते। बाधज्ञानस्य पूर्वज्ञान अप्रामाण्यग्राहकत्वे गालिदानादिस्थले दुःख अनुपपत्तिः किल इति विचारः। व्यञ्जनाजन्यज्ञाने बाधज्ञानेन न अप्रामाण्यज्ञानम् इति काव्यप्रकाशादौ स्पष्टमिति प्रतिपादनम्। बाधनिश्चयस्य सर्वथा प्रतिबन्धकत्वाभावः इति उपपादनम्। अप्रामाण्यग्रहाभावसम्पादनद्वारा योग्यताज्ञानस्य उपयोगः इति विशेषः। बाधनिश्चयस्य बोधप्रतिबन्धकत्वाभावे लक्षणास्थले अनुपपत्तिः भवति किल इति शङ्का, तस्याः परिहारः। शाब्दबोधप्रयोजकसमभिव्याहृतपदप्रतिपाद्यकार्यशक्तिमत्वं योग्यता इति वाक्यपदीयकारस्य मतप्रदर्शनम्। पूर्वस्मिन् पाठे किमुक्तम्? पक्षे साध्याभावनिश्चयः बाधः, अनुमितौ अप्रामाण्यग्रहं जनयति इति उपपादितं वर्तते। योग्यतास्वरूपनिर्णयसन्दर्भे नैयायिकमतनिरूपणावसरे एतत् उपपादितम्। तस्य अर्थात् साध्याभावनिश्चयात्मकः यः बाधः, तस्य हेत्वाभासत्वमित्युक्तं पूर्वं नैयायिकमतानुसारेण। इदानीम् उच्यते साध्यबाधः न हेत्वसाधारणदोषः इति अत्र उपपाद्यते यथा ग्रन्थम् मञ्जूषानुरोधेन। कथम् इत्युक्तौ सामान्यतः किमुच्यते? तद्वत्ता बुद्धिं प्रति तदभाववत्ता निश्चयस्य प्रतिबन्धकत्वम्, एवञ्च बाधबुद्धेः प्रतिबन्धकत्वं भवतु, तेनैव निर्वाहः भवति, एवञ्च साध्यबाधस्य विशेषरूपेण हेत्वाभासेषु परिगणनं न युक्तं किल इति अयमेकः अंशः। किञ्च पक्षे
హేత్వభావస్యైవ హేతుబాధస్య హేత్వాభాసత్వం ఉచితం నతు పక్షే సాధ్యాభావ నిశ్చయస్య. న్యాయభాష్యవార్తికకారాభ్యాం తథైవ ప్రతిపాదితం వర్తతే. నామ పక్షే హేత్వభావః హేతుబాధః తస్యైవ హేత్వాభాసత్వం ఉపపాదితం వర్తతే. ఇదం రజతం ఇతి భ్రమః జాతః. భ్రమోత్తరం బాధజ్ఞానం వర్తతే. నేదం రజతం ఇది బాధజ్ఞానమపి అస్తి భ్రమ అనంతరం. తేన ఇదం రజతం ఇది జ్ఞానం అప్రమా ఇది రజత జ్ఞానే. రజత జ్ఞానం కీదృశం? భ్రమాత్మకం. తత్ర అప్రామాణ్య బుద్ధిః జాయతే ఇతి రజత జ్ఞాననిష్ట అప్రామాణ్య జ్ఞానం ప్రతి నేదం రజతం ఇతి బాధ జ్ఞానస్య కారణత్వం వక్తవ్యం. ఏవం స్ఫటికే రక్తత్వాభావ జ్ఞానం ప్రమా. శ్వేతవర్ణః భవతి అతః రక్తత్వాభావ జ్ఞానం ప్రమా. జపాపుష్ప సాన్నిధ్యేన జపాపుష్పం తత్ర రక్తవర్ణం భవతి తత్ సాన్నిధ్యేన ఉపాధివశాత్ తత్ర స్ఫటికే రక్తత్వ జ్ఞానం జాయతే అస్మాకం. అనుభవసిద్ధం ఏతత్. ఏవం చ సోపాధికతద్రక్తత్వ జ్ఞానం అప్రమా ఇతి అప్రామాణ్య బుద్ధిం ప్రతి రక్తత్వాభావ జ్ఞానస్య కారణత్వం ఇతి అవశ్యం అంగీకార్యం కిల. ఏవం రీత్యా బాధజ్ఞానస్య తజ్ఞాననిష్ట అప్రామాణ్యగ్రహజనకతయా నిర్వాహే తస్య క్వచిత్ జ్ఞాన ప్రతిబంధకత్వం కుత్రచిత్ పూర్వజ్ఞాన అప్రామాణ్య గ్రాహకత్వం ఇతి ఉభయోః కల్పన ఆవశ్యకత కుతః. కల్పనావశ్యకత కుతః ఇతి ప్రశ్నః. ఏవం చ బాధజ్ఞానస్య పూర్వజ్ఞాన అప్రామాణ్య గ్రాహకత్వమేవ భవతు. బాధజ్ఞానం పూర్వజ్ఞాన అప్రామాణ్యం అర్థాత్ బాధజ్ఞానం కిం కరోతి? పూర్వజ్ఞానే అప్రామాణ్య గ్రహం అర్థాత్ ఇదం జ్ఞానం అప్రమా ఇతి అప్రామాణ్య బుద్ధిం జనయతి. తమేవ భవతు బాధజ్ఞానస్య ఏవమేవ కారణత్వం భవతు. ఏవం చ ఏతవత కిం ఫలితం? బాధజ్ఞానస్య పూర్వజ్ఞాన అప్రామాణ్య గ్రాహకత్వం ఇతి. తత్ర కశ్చన విశేషః ఇదానీం ప్రదర్శ్యతే. వన్నినా సించతి ఇదం రజతం నేదం రజతం. తత్ర వన్నినా సించతి ఇతి ఉక్తం వాక్యప్రయోగః కృతః. తత్ర తత్రాపి జ్ఞానద్వయం వర్తతే. కథం ఇదం రజతం ఇది భ్రమాత్మకం జ్ఞానం. నేదం రజతం తదుత్తరం బాధజ్ఞానం. తద్వత్ వన్నినా సించతి ఇచ్చత్ర జ్ఞానద్వయం నాస్తి. యథా ఇదం రజతం నేదం రజతం తత్ర భ్రమాత్మకస్థలే జ్ఞానద్వయం తద్వత్ జ్ఞానద్వయం నాస్తి వన్నినా సించతి. తథాపి వన్నికరణకం సేచనం అప్రసిద్ధం ఇది లోక ప్రసిద్ధిః వర్తతే. ఏవం చ అనయా లోక ప్రసిద్ధ్యా వన్నికరణక సేచనం బాధితం ఇది బాధితత్వ జ్ఞానం జాయతే. తేన బాధితత్వ జ్ఞానేనైవ వన్నీకరణక సేచనే అప్రామాణ్య బుద్ధిః జాయతే ఇతి లోక ప్రసిద్ధ స్థలే. ఏవం రీత్యా ఉపపాదనీయం.
यत्र भ्रमात्मकं बाध ज्ञानं तत्र भवतु ज्ञानद्वयं। परंतु यत्र ज्ञानद्वयं न वर्तते लोक प्रसिद्धिः वर्तते। वन्निकरणकं सेचनं मया कथं कर्तव्यं वन्निकरणकं सेचनं सुतराम् अप्रसिद्धम्। एतादृशः अनुभवः वर्तते। एवञ्च तज्ज्ञानं बाधितम्, अतः वन्निकरणकसेचनं बाधितम् इति बाधितत्वग्रहः जायते। तेनैव वन्निकरणकसेचनज्ञाने अप्रामाण्यबुद्धिः जायते किल। एवं रीत्या वह्निना सिञ्चति इत्यत्र उपपादनं कार्यम्। अत्र कश्चन आक्षेपः, बाधज्ञानस्य क्वचित् पूर्वज्ञान अप्रामाण्यग्राहकत्वम् इत्युक्तं पूर्वम्। बाधज्ञानस्य पूर्वज्ञान अप्रामाण्यग्राहकत्वम् बाधज्ञानस्य, अर्थात् बाधज्ञानम् इदं ज्ञानम् अप्रमा इति अप्रामाण्यबुद्धिं जनयति पूर्वस्मिन् ज्ञाने। तर्हि गालिदानादिस्थले दुःख अनुपपत्तिः। कथं गालिदानं नाम किं, कथं दुःखानुपपत्तिः इत्युक्तौ उपपाद्यते। गालिवाक्यबोध्य अर्थस्य अभावेन तत्र बाधनिश्चयो भवति इति बाधज्ञानेन गालिवाक्यबोध्यार्थविषयकज्ञाने अप्रामाण्यज्ञानस्य उदयात् गालिवाक्यश्रवणेन दुःख अनुपपत्तिः। प्रवृत्ताविव तत्रापि अप्रामाण्यग्रहाणास्कन्दित गालिवाक्यार्थज्ञानस्यैव दुःखहेतुत्वात्। अर्थात् गालिवाक्यार्थजन्यं दुःखजनकम्। कीदृशं गालिवाक्यार्थ ज्ञानम्? अप्रामाण्यग्रहाणास्कन्दितगालिवाक्यार्थविषयक ज्ञानम्। प्रकृते पूर्वोक्तरीत्या गालिवाक्यार्थविषयकज्ञाने बाधज्ञानेन इदं ज्ञानमप्रमा इति अप्रामाण्यज्ञानं जातम्। अतः अत्र दुःख अनुपपत्तिः इति आक्षेपः कृतः। तस्य समाधानमुच्यते, अप्रामाण्यग्रहास्कन्दितगालिवाक्यार्थज्ञानात् दुःखं नैव जायते, सत्यम्। तथापि व्यञ्जनावृत्या जायमानेन गालिवाक्यप्रयोक्तादुष्टः इति ज्ञानं जातम्। वस्तुतः गालिवाक्यार्थ बोध्यार्थविषयकज्ञाने अप्रामाण्यज्ञानं जातम्। तथापि येन गालिवाक्यं प्रयुक्तं सः प्रयोक्ता दुष्टः इति ज्ञानेन तत्र दुःखोत्पत्तिः। अर्थात् अत्र मध्ये व्यञ्जनायाः प्रवेशः तत्र अपेक्षते। अतः न काचित् अनुपपत्तिरिति मञ्जूषायाम् उपपादितं वर्तते। व्यञ्जनाजन्यज्ञाने बाधनिश्चयेन अप्रामाण्यग्रहः कुतः न भवति इति प्रश्नः भवति। तस्य समाधानमुच्यते, व्यञ्जनाजन्यज्ञाने बाधज्ञानेन इदं ज्ञानमप्रमा इति तत्र अप्रामाण्यग्रहः न भवति इति काव्यप्रकाशादावुक्तम् इति मञ्जूषाकारेण स्पष्टीकृतम्। अयं विषयः कुत्र उपलभ्यते? मञ्जू काव्यप्रकाशादौ स्पष्टमित्युक्तम्, काव्यप्रकाशग्रन्थे नास्ति, परन्तु काव्यप्रकाशव्याख्याने उद्योते प्रदीपोद्योते नागेशेन अयं विषयः स्पष्टीकृतः। काव्यप्रकाशग्रन्थः कः, कथं नागेशेन अर्थात्
कः विषयः स्पष्टीकृतः व्यञ्जनाजन्यज्ञाने बाधज्ञानेन अप्रामाण्यग्रहः नोत्पद्यते इति विषयः स्पष्टीकृतः कथमित्युक्तौ काव्यप्रकाशे लक्षणनिरूपणसन्दर्भे गौणी शुद्धा इति लक्षणायाः द्वैविध्यमुक्तम् तदनन्तरं सारोपासाध्यवसाना इति गौण्याः द्वैविध्यं पुनः प्रदर्शितम् सादृश्यसम्बन्धमूलकत्वम् अत्र अनयोः सारोपलक्षण एवं साध्यवसानलक्षण अनयोः सादृश्यसम्बन्धमूलकत्वम् अर्थात् गौणीलक्षण गुणादागत गौणी सादृश्यमूलकत्वम् अग्निर्माणवकः अत्र सारोपलक्षणायाः साध्यवसायलक्षणायाः किम् उदाहरणं प्रदर्शितं काव्यप्रकाशग्रन्थे इत्युक्तौ सारोपायाः गौर्वाहीकः साध्यवसानायाः गौरयम् इति उदाहरणद्वयं तत्र प्रदर्शितम् सम्बन्धान्तरमूलकलक्षणा शुद्धा सापि सारोपा साध्यवसाय नाम शुद्धा सारोपा शुद्धा साध्यवसाना इति शुद्धसारोपायाः आयुर्घृतम् इति उदाहरणम् शुद्धसाध्यवसानलक्षणायाः आयुरेवेदम् इति उदाहरणम् तत्र प्रदर्शितम् वर्तते तदुत्तरम् काव्यप्रकाशकृता मम्मटेन किमुक्तम् वर्तते अत्र गौणभेदयोः भेदेपि नाम गौणभेदयोः सारोपासाध्यवसान भेदेपि ताद्रूप्यप्रतीतिः सर्वदैव अभेदावगमश्च प्रयोजनम् इत्युक्तम् गौणभेदयोः वस्तुतः भेदः वर्तते तथापि तत्र ताद्रूप्यप्रतीतिः सर्वदा अभेदावगमश्च प्रयोजनम् शुद्धभेदयोः अन्यवैलक्षण्येन अव्यभिचारेण च कार्यकारित्वादि इति तत्र वैलक्षण्यं प्रदर्शितं वर्तते गौर्वाहीकः इत्युदाहरणे गौः वाहीकः तयोः भेदः वर्तते तथापि तादृप्यप्रतीतिः तत्र प्रयोजनम् ताद्रूप्यप्रतीतिः अभेदप्रतीतिः इत्युक्तम् आद्ये ताद्रूप्यप्रतीतिः गौरयम् अत्र अभेदप्रतीतिः प्रयोजनम् फलम् इत्युक्तम् एवम् शुद्धा सारोपा इति उक्तम् किल तत्र आयुर्घृतम् शुद्धा सारोपायाः उदाहरणम् तत्र जनकान्तरवैलक्षण्येन कार्यकारित्वम् जनकान्तरवैलक्षण्येन अर्थात् आयुर्जनकम् घृतम् इति आयुर्वेदम् तत्र नियमेन कार्यकारित्वम् तत्र प्रयोजनम् आयुर्वेदम् घृतम् इति काव्यप्रकाशव्याख्यानसन्दर्भे उद्योतकृत एवं विशेषः प्रदर्शितः तद्व्याख्याने शक्यतावच्छेदकारूपेण शक्यतावच्छेदकप्रकारक एव तीरादिबोधः लक्षणायां भवति इति तत्र प्रमाणं प्रदर्शयति शक्यतावच्छेदकप्रकारक एव तीरादिबोधः गङ्गायां घोषः इति गौतमसूत्रे एवं पुंयोगादाख्यायाम् इति पाणिनिसूत्रे महाभाष्ये च स्पष्टम् इति प्रमाणं प्रदर्शितम् एवञ्च गङ्गायां घोषः इत्यत्र शक्यतावच्छेदकारूपेण शक्यतावच्छेदकप्रकारक एव बोधः इत्युक्तम्
अर्थात् तत्र गंगायां घोषः इत्यत्र गंगापदस्य प्रवाहः शक्यार्थः लक्ष्यार्थः तीरं तीरबोधः कथं भवति इच्छुक्तो तत्र शक्यतावच्छेदक आरोपः नाम गंगात्वारोपः एवञ्च गंगात्वेन रूपेण तीरबोधः अत एव शैत्यपावनत्वादि फलप्रतीतिः व्यञ्जनया भवति अर्थात् व्यज्यते इति व्याख्यातम् आरोपेण बोधे पुंयोगात् आख्यायाम् इति सूत्रस्थं भाष्यं प्रमाणत्वेन प्रदर्शितम् तत्र भाष्ये गोपी गोपस्य स्त्री पुंयोगादाख्यायां निष्प्रत्ययः गोपसम्बन्धिस्त्रीत्वेन लक्षण एवञ्च गोपस्य स्त्री इत्यर्थे गोपस्य तस्येदम् अन्प्रत्यये इदानीं गोपी इत्यस्य साधुत्वं स्यात् गोपी नाम गोपसम्बन्धिस्त्रीत्वेन लक्षण तर्हि गोपस्य स्त्री तदर्थे तस्येदम् इति सूत्रेण अन्प्रत्ययः स्यात् तर्हि गोपी गोपी इत्यस्य साधुत्वं स्यात् इति शंका कृता तद्धितस्य तस्येदम् तद्धितस्य अन्प्रत्ययस्य प्रकृते वैकल्पिकत्वात् गोपस्य इयं स्त्री इति वाक्यस्यैव वा साधुत्वम् गोपी इत्यस्य वा साधुत्वम् गोपस्य इयं स्त्री इति वाक्यस्य वा साधुत्वम् इति नियमः तर्हि गोपी इत्यस्य असाधुत्वापत्तिः इति शंका आक्षेपः कृतः भाष्ये कृत्वा तदनन्तरम् नावश्यम् अयमेव अभिसम्बन्धो भवति तस्येदमिति गोपस्य स्त्री तस्येदम् इति तस्यैव अभिसम्बन्धः इति नियमः नास्ति किन्तु दाम्पत्यसम्बन्धमूलकः सोऽयम् इत्यपि अभिसम्बन्धः भवति सोऽयम् तत्र चतुर्भिः प्रकारैः अतस्मिन् सः इत्येतद् भवति इति प्रतिपादितम् कथम् तादर्ध्यात् ताद्धर्म्यात् तत्सामीप्यात् एवम् तत्साहचर्यात् आरोप्यते ताद्रूप्यम् न तु मुख्यमित्याह इति कैयटस्य व्याख्यानम् अनया किम् प्राप्तम् शक्यतावच्छेदकप्रकारक एव लक्ष्यार्थबोधः इति अनेन भाष्येन एवम् पूर्वोक्त प्रमाणैः साकम् अयमर्थः फलितः अत्र शङ्का जायते गङ्गायां घोषः तत्र आरोपितगङ्गात्वेन बोधः एवञ्च गङ्गात्वप्रकारकतेरविशेष्यकबोधः तस्य भ्रमत्वेन शास्त्रज्ञानवताम् सर्वथा भ्रमत्वेन ग्रहाच्च तेरत्वेन तेरविशेष्यकबोधः गङ्गात्वप्रकारकतेरविशेष्यकबोधः इत्युक्तौ तज्ज्ञानम् भ्रमात्मकम् तर्हि तस्य भ्रमत्वेन ग्रहात् ज्ञानात् तदुत्तरम् गङ्गागतशैत्यपावनत्वादि फलम् प्रतीतिरूपम् फलम् न सिध्यति किल भ्रमात्मकज्ञानस्य कार्यसाधकत्वम् नास्ति अत एव शुक्तौ इदम् रजतम् इति ज्ञानम् जातम् इदम् ज्ञानम् भ्रमात्मकम् अतः भ्रमत्वज्ञानवताम् प्रवृत्तिः न भवति किल अतः शैत्यपावनत्वादिप्रतीतिः कथम् भ्रमात्मकज्ञानात् इति आक्षिप्य तस्य समाधानमुक्तम्
ಕಾವ್ಯ ಪ್ರಕಾಶ ವ್ಯಾಖ್ಯಾನೇ ವ್ಯಂಜನಾವ್ಯಾಪಾರೇಣ ಮಧ್ಯೆ ಪ್ರವಾಹಾಭಿನ್ನಂ ತೀರಂ ಇತಿ ಲಕ್ಷ್ಯಾರ್ಥೇ ಶಕ್ಯಾರ್ಥ ಅಭೇದ ಬುದ್ಧಿ ಜಾಯತೆ. ಪ್ರವಾಹಾಭಿನ್ನಂ ತೀರಂ ಏವಂಚ ಮಧ್ಯೆ ಜಾಯಮಾನ ಅಭೇದ ಬುದ್ಧ್ಯಾ ಅಭೇದ ಬುದ್ಧಿ ಕೇನ ವ್ಯಂಜನ ವ್ಯಾಪಾರೇಣ ತೇನ ಗಂಗಾಗತ ಶೈತ್ಯ ಪಾವನತ್ವಾದಿ ಪ್ರತೀತಿ ಭವತಿ. ಕುತ್ರ ತೀರೆ ಯದ್ಯಪಿ ಪ್ರವಾಹಾಭಿನ್ನಂ ತೀರಂ ಇತಿ ಜ್ಞಾನಂ ಬಾಧಿತಂ. ಕುತಃ ಜ್ಞಾನಸ್ಯ ಬಾಧಕಂ ಪ್ರವಾಹತ್ವಾಭಾವವತ್ ತೀರಂ ಇತಿ ಬಾಧಜ್ಞಾನಂ ಅಸ್ತಿ. ಅತಃ ಪ್ರವಾಹಾಭಿನ್ನಂ ತೀರಂ ಇತಿ ಬಾಧಿತಂ ಜ್ಞಾನಂ. ತಥಾಪಿ ಪ್ರವಾಹಾಭಿನ್ನಂ ತೀರಂ ಇತಿ ಬೋಧಃ ಕೇನ ಜಾಯತೆ ವ್ಯಂಜನಾವ್ಯಾಪಾರೇಣ ಜಾಯತೆ. ತತ್ರ ಬಾಧಜ್ಞಾನೇನ ಅಪ್ರಾಮಾಣ್ಯ ಬುದ್ಧಿಃ ನೈವ ಜಾಯತೆ. ಅತಃ ತೇನ ಪ್ರವಾಹಾಭಿನ್ನಂ ತೀರಂ ಇತಿ ಮಧ್ಯೆ ಜಾಯಮಾನ ಜ್ಞಾನೇನ ಶೈತ್ಯ ಪಾವನತ್ವಾದಿ ಪ್ರತೀತಿ ತೀರೇ ಭವತ್ಯೇವ. ಏವಂಚ ಅನೇನ ಪ್ರಕಾರೇಣ ಅಭೇದಬೋಧಸ್ಯ ಲಕ್ಷಣಾಮೂಲಕ ವ್ಯಂಜನ ವ್ಯಾಪಾರ ಜನ್ಯತ್ವೇನ ತತ್ರ ಬಾಧಜ್ಞಾನಸ್ಯ ಅಪ್ರಾಮಾಣ್ಯ ಗ್ರಾಹಕತ್ವಂ ನಾಸ್ತಿ. ಏತಾದೃಶಂ ಪ್ರತಿಪಾದನಮೇವ ಯುಕ್ತಂ ಉಚಿತಂ. ಅತಏವ ಗೌಣಭೇದಯೋಃ ಭೇದೇಪಿ ತಾದ್ರೂಪ್ಯ ಪ್ರತೀತಿಃ ಏವಂ ದ್ವಿತೀಯ ಸ್ಥಳೇ ಸರ್ವದೈವ ಅಭೇದಾವಗಮಶ್ಚ ಪ್ರಯೋಜನಂ ಇತಿ ಮಮ್ಮಟೇನ ಯದುಕ್ತಂ ವರ್ತತೆ ತತ್ ಸಂಗಚ್ಛತೆ. ಅರ್ಥಾತ್ ಅಭೇದ ಪ್ರತೀತಿಃ ತತ್ರ ವ್ಯಜ್ಯತೆ ಪ್ರಯೋಜನಂ ತತ್ರ ವ್ಯಜ್ಯತೆ. ಅರ್ಥ ತಸ್ಯ ಬಾಧಜ್ಞಾನಸ್ಯ ಅಪ್ರಾಮಾಣ್ಯ ಗ್ರಾಹಕತ್ವಂ ನಾಸ್ತಿ ಇತಿ ಮಮ್ಮಟಸ್ಯ ಆಶಯಃ. ವ್ಯಂಜನಾಜನ್ಯ ಜ್ಞಾನೇ ಬಾಧನಿಶ್ಚಯಸ್ಯ ಅಪ್ರಾಮಾಣ್ಯ ಗ್ರಾಹಕತ್ವಂ ನಾಸ್ತಿ ಇತಿ ಏವಂ ರೀತ್ಯ ಮಮ್ಮಟಂ ಪ್ರಮಾಣೀಕೃತ್ಯ ಸಮರ್ಥಯಾಮಾಸ ಮಂಜೂಷಾಕಾರ. ಏವಂ ಪ್ರಕಾರಾಂತರೇಣ ಸಮಾಧಾನಂ ಪ್ರದರ್ಶಯತಿ ಯದ್ವಾ ಇತಿ ಗ್ರಂಥ ಸಂದರ್ಭೇಣ. ಕಿಂ ವದತಿ ತತ್ರ ಮಂಜೂಷಾಯಾಂ ವ್ಯಂಜನಾಜನ್ಯ ದುಷ್ಟತ್ವ ಜ್ಞಾನೇನ ಗಾಳಿವಾಕ್ಯ ಶ್ರವಣಾತ್ ದುಃಖಂ ಜಾಯತೆ ಇತಿ ಸ್ವೀಕಾರ್ಯಂ ತೇನ ಗೌರವಂ ವರ್ತತೆ. ಅತಃ ಗಾಳಿದಾನ ಸ್ಥಳೇ ತಮೋಗುಣಸ್ಯ ಉದ್ರೇಕಃ ತೇನ ಸತ್ವರಜೋಗುಣಯೋಃ ತಿರಸ್ಕಾರಃ ಭವತಿ. ಅತಃ ಪ್ರಾಥಮಿಕ ಬೋಧೇಪಿ ಅಪ್ರಾಮಾಣ್ಯ ಬುದ್ಧಿಃ ನ ಜಾಯತೆ ಇತಿ ತತ್ರ ತಚ್ಛ್ರವಣೇನ ನಾಮ ಪ್ರಾಥಮಿಕ ಬೋಧೇನ ದುಃಖೋತ್ಪತ್ತಿಃ ಉಪಪದ್ಯತೆ. ಅತಃ ಗಾಳಿ ದಾನಾದಿ ಸ್ಥಳೇಪಿ ಬಾಧಜ್ಞಾನೇನ ತತ್ರ ಅಪ್ರಾಮಾಣ್ಯ ಗ್ರಹೇ ದುಃಖ ಅನುಪಪತ್ತಿಃ ಕಿಲ ಇತಿ ಕಿಲ ಶಂಕಾಕೃತ ಇದಾನೀಂ ತಾದೃಶೇ ಶಂಕಾ ನಿರಸ್ತಾ ವರ್ತತೆ. ಏವಂಚ ಏತಾವತ ಗ್ರಂಥೇನ ಬಾಧಜ್ಞಾನಂ ನ ಕ್ವಾಪಿ ಪ್ರತಿಬಂಧಕಂ ಇತಿ ಮಂಜೂಷಾ ಕೃತ ಸ್ಪಷ್ಟೀಕೃತಂ ವರ್ತತೆ. ಯೋಗ್ಯತಾ ಜ್ಞಾನಸ್ಯ ಶಾಬ್ದಬೋಧ ಕಾರಣತಾವಾದಿ ನೈಯಾಯಿಕ ಮತಂ ಯತ್ ವರ್ತತೆ ತತ್ ನಿರಸ್ತಂ. ಅರ್ಥಾತ್ ಯೋಗ್ಯತಾ ಜ್ಞಾನಂ ಶಾಬ್ದಬೋಧಂ ಪ್ರತಿ ಕಾರಣಂ ಇತಿ ಕಿಲ ನೈಯಾಯಿಕಾನಾಂ ಮತಂ ತತ್ ಏತಾವತ್ ಪರ್ಯಂತಂ ಏತಾವತ ಗ್ರಂಥೇನ ತತ್ ನಿರಸ್ತಂ ವರ್ತತೆ. ನಿರಸ್ತೇಪಿ ತದಂಗೀಕಾರೇ ಭವತು. ಯೋಗ್ಯತಾ ಜ್ಞಾನಂ ಯೋಗ್ಯತಾ ಅಂಗೀಕ್ರಿಯತೆ ಶಬ್ದಬೋಧಿ ಸಹಕಾರಿ ಕಾರಣೇಶು ಯೋಗ್ಯತಾ ಯಾ ಅಂಗೀಕೃತ ಭವದ್ಭಿಃ
मयापि अङ्गीक्रियते परन्तु तदङ्गीकारे कुत्र तस्य उपयोगः इति विचारणीयम् तदेव विव्रियते योग्यताज्ञानस्य साक्षात् शब्दबोधजनकत्वं नास्ति किन्तु तज्ज्ञानं योग्यतासन्देह अयोग्यतानिश्चयप्रसक्तं यत् अप्रामाण्यज्ञानं तदभावविशिष्टबुद्धिजनकम् तत्र विशिष्टबुद्धौ विशेषणीभूतः यः अप्रामाण्यग्रहाभावः तत्र प्रतियोगिकः अप्रामाण्यग्रहः तत्र प्रतिबन्धकत्वं योग्यताज्ञानस्य इति एवं रीत्या समन्वयः कार्यः एवञ्च अप्रामाण्यग्रहाभावसम्पादनद्वारा योग्यताज्ञानस्य उपयोगः इति ज्ञातव्यम् योग्यताज्ञानञ्च प्रवृत्याद्युपयोगि तत्र ज्ञाने यदि सन्देहः अथवा अयोग्यतानिश्चयः तर्हि पूर्वोक्तं ज्ञानम् अप्रमा इति अप्रामाण्यग्रहः जायते यथा वह्निना सिञ्चति वह्निकरणकं सेचनम् इति बोधः तत्र वक्तव्यः परन्तु अत्र बाधः वर्तते वह्नौ सेचनक्रियानिरूपितकरणत्वयोग्यता नास्ति इति अयोग्यतानिश्चयः वर्तते क्वचित् योग्यता अस्ति वा न वा इति संशयः जायते प्रवृत्याद्युपयोगि च शब्दबोधजनकं योग्यताज्ञानं यत्र संशयः अथवा अयोग्यता निश्चयो वा तत्र वह्निकरणकं सेचनम् इति यत् ज्ञानं वर्तते तत् अप्रमा इति पूर्वोक्तज्ञाने अप्रामाण्यबुद्धिः जायते यदा अप्रामाण्यबुद्धिः जायते तदानीं तादृश अप्रामाण्यज्ञानाभावविशिष्टबोधजनकं योग्यताज्ञानं प्रवृत्याद्युपयोगि इति वक्तव्यम् पूर्वं किमुक्तम् पूर्वोक् अप्रामाण्यवह्निकरणकं सेचनम् इति यत् ज्ञानं तत् तत्र अप्रामाण्यबुद्धिः जाता तादृश अप्रामाण्यज्ञानाभावविशिष्टबोधजनकं योग्यताज्ञानं प्रवृत्याद्युपयोगि अप्रामाण्यज्ञानाभावविशिष्टबोधे विशेषणीभूतः अभावः अप्रामाण्यज्ञानाभावः पूर्वयदुक्तं तदेव पुनरुच्यते तत्प्रतियोगी अप्रामाण्यज्ञानम् तत्प्रतिबन्धकतया योग्यताज्ञानस्य शब्दबोधोपयोगित्वम् इति एवं रीत्या योग्यताज्ञानस्य कुत्र उपयोगः इति मञ्जूषाकृता स्पष्टीकृतं वर्तते बाधनिश्चयस्य यदि बोधप्रतिबन्धकत्वं नास्ति तर्हि गङ्गायां घोषः इति लाक्षणिकस्थले अनुपपत्तिः वर्तते इति अनुपपत्तिः आशङ्क्यते कथं गङ्गायां घोषः तत्र सत्यपि शक्यार्थबाधे नाम घोषाधिकरणत्वं प्रवाहस्य बाधितं तत्र सत्यपि शक्यार्थबाधे यदि बोधः स्यात् तर्हि अनुपपत्तिः नास्ति अर्थात् शक्यार्थबाधः तथापि यदि बोधः तर्हि अनुपपत्तिः कुत्र वर्तते तदानीं लक्षणादीजं नास्ति मुख्यार्थबाधे तद्योगे मुख्यार्थबाधरूपलक्षणाबीजं
नास्ति अनुपपत्ति रूप लक्षणा बीजं नास्ति तरिहि गंगायां घोषः लक्षणा न स्यात् इति आक्षेपः कृतः। तस्य समाधानमुच्यते लक्षणायां शक्यार्थबाधः न मूलम्, किन्तु जायमान शक्यार्थबुद्धौ अप्रामाण्य ग्रहः इति अभिप्रायः। अर्थात् तत्र किमुक्तं, मुख्यार्थबाधे तद्योगे इति मूले उक्तं, मुख्यार्थबाधः मूले लक्षणा बीजत्वेन प्रदर्शितम् इति, परन्तु तथा न, किन्तु जायमान शक्यार्थ बुद्धौ अप्रामाण्यग्रहः तत्र लक्षणा बीजम्। लक्षणा प्रवृत्तौ मुख्यार्थबाधे तद्योगे मुख्यार्थबाधः बीजत्वेन प्रदर्शितम्, गंगायां घोषः घोषनिरूपित अधिकरणत्ववान् प्रवाहः इति बोधः जायते वा? नैव जायते। कुतः? घोषनिरूपित अधिकरणत्वाभाववान् प्रवाहः इति बाधज्ञानं वर्तते। तद्वत्ता बुद्धिं प्रति तदभावोक्ता निश्चयस्य प्रतिबंधकत्वम्, अतः मुख्यार्थबाधः अत्र इति वक्तव्यम्। एवञ्च मुक्तरीत्या बाधनिश्चयस्य ज्ञानप्रतिबंधकत्वाभावेपि प्रवाहः घोषाधिकरणत्ववान् इति ज्ञानम् अप्रमा इति पूर्वज्ञानस्य अप्रामाण्यग्राहकत्वं तदेव लक्षणायाः मूलम् अथवा बीजम् इति। एवञ्च योग्यतानिश्चयस्य न साक्षात् शब्दबोधजनकत्वं, किन्तु अप्रामाण्यज्ञानाभावविशिष्टबोधस्यैव प्रवृत्त्याद्युपयोगिता विशिष्ट शब्दबुद्धिं प्रति प्रयोजकत्वम् इति वक्तव्यम्। तच्च तत्र विशेषणीभूताभावप्रतियोगिप्रतिबन्धकतया तत्र एतन्निश्चयप्रयोज्यत्वेन एतावतैव शब्दबोधकारणत्वोक्तिः प्राचाम्। वाक्यपदीयकारेण योग्यतास्वरूपं प्रकारान्तरेण प्रदर्शितं वर्तते, तन्मतं मञ्जूषाकृता प्रदर्शितम्। किमिति? शाब्दबोधप्रयोजकसमभिव्याहृतपदप्रतिपाद्यकार्यशक्तिमत्वं योग्यता, सा च योग्यता शब्दबोधे भासते। यथा जलमानया इत्युक्तम्, जलाद्यानयनानुकूलत योग्यता घटादौ वर्तते, घटेन जलमाहर। यदि घटः सच्छिद्रः भवति तर्हि जलाहरणं न सम्भवति, अतः जलाहरणानुकूलत्वं सच्छिद्रघटे नास्ति इति सच्छिद्रेतरस्यैव घटस्य जलाहरणयोग्यतया सच्छिद्रेतरत्वप्रकारकः बोधः जायते। इत्थं समभिव्याहृतपदप्रतिपाद्यं कार्यं किं भवति? घटेन जलाहरणं तन्निरूपितशक्तिमत्वं कुत्र वर्तते? सच्छिद्रेतरघटे वर्तते। एवञ्च तादृशशक्तिमत्वरूपयोग्यता शब्दबोधे भासते इति वाक्यपदीयकारस्य अभिप्रायः। अत्र शङ्का जायते घटेन जलमाहर, तत्र घटत्वेन सामान्यरूपेण सच्छिद्रेतरत्वविशिष्टघटस्य विशेषस्य बोधेनैव निर्वाहे शक्तिरूपयोग्यतायाः शब्दे भानं किमर्थम्? वाक्यपदीयकृता तथा अङ्गीकृतं किल, तावत्पर्यन्तमनुधावनं किमर्थम् इति शङ्का कृता। तस्याः समाधानम् उच्यते, तर्हि तत्र लक्षणापत्तिः
इति। अर्थात् सामान्यरूपेण विशेषबोधे लक्षण काव्यप्रकाशकृत अङ्गि आश्रिता वर्तते। सामान्यरूपेण विशेषबोधे अर्थात् घटेन जलमाहर घटत्वेन सामान्यरूपेण सच्छिद्रेतरत्वविशिष्टघटस्य विशेषस्य बोधः भवति सामान्येन भवति किल। एवञ्च शक्तिरूपयोग्यतापर्यन्तं कुतः स्वीक्रियते इत्युक्तौ सामान्यरूपेण विशेषबोधे लक्षणा अङ्गीकर्तव्या स्यात्। यथा त्वामस्मि वच्मि इति श्लोकः तत्र लक्षणामूलगूढव्यङ्ग्यप्राधान्यस्य भेदद्वये अर्धान्तरसङ्क्रमितवाच्यस्य उदाहरणम्। अर्थात् लक्षणामूलगूढव्यङ्ग्यप्राधान्यस्य अर्धान्तरसङ्क्रमित अत्यन्ततरस्कृतवाच्यम् इति भेदद्वयम्। तत्र अर्धान्तरसङ्क्रमितवाच्यस्य इदम् उदाहरणम्। वच्मि इत्यस्य उपदेशादौ लक्षण इत्युक्तम्। एवञ्च अन्वयप्रयोजकसमभिव्याहृतपदप्रतिपाद्यकार्यशक्तिमत्वम् योग्यता सा च शब्दबोधे भासते। नो चेत् लक्षणाश्रयेण प्रयुक्त गौरवम् स्यात् इति वाक्यपदीयकृता यत् योग्यतायाः स्वरूपम् प्रदर्शितम् तदपि मञ्जूषायाम् निरूपितम् वर्तते।